हराय श्री कृष्णाय नमः। हरिः ओम्। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अगजा आनपद्मार्कं गजाननमहानिशमनेकदन्तं भक्तानामेकदन्तं भाग्ये यस्मद्वीरत्वत्कृतवर्षित्यवर्षान्तं विघ्नं निघ्नन्तमनगं विष्णुसेनं तमाश्रये। अयं सुमुहूर्तस्तु तदेव लग्नं तदेव तदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीं तं यत्स्मरामि यत्र योगेश्वरो कृष्णेश्वरो पार्थोदमित्रः कुण्डोदिर्मिद्रम् अस्यन्त्रयन्तो माये झलः पुरुष्यावासितेषां नित्याभिवक्तनं योगक्षेमं नमाम्यहम्। सर्वदा सर्वकार्येषु नास्तेयाश मङ्गलन्येषां हृदयस्थो भगवन्मङ्गलायतनं हरिः लाभस्तेषं दयास्तेषं कृतास्तेषं पराभवायेषं वीरश्यामो हृदयात्कृतनर्दना आपदमापात्तारन्दाकारं सर्वसम्पदां लोकाभिरामं श्रीरामं वियो वियो नमाम्यहम्। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसारके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। लक्ष्मीनारायणाभ्य नमः उमामेश्वराभ्य नमः वाणी हिरण्यगर्भाभ्य नमः श्रीपुरन्दरेश्वराभ्य नमः नन्दशिवशिष्टाभ्य नमः सीतारामाभ्य नमः सर्वदिग्देवताभ्यां नमः। ओं सर्वभूदेवताभ्यां नमः राष्ट्रदेवताभ्यां नमः ग्रामदेवताभ्यां नमः गृहदेवताभ्यां नमः मातृपितृदेवताभ्यां नमः इन्द्रादिष्टदिक्पालकदेवताभ्यां नमः आदित्यनवग्रहदेवताभ्यां नमः आदित्याय सोमाय मंगलाय बुधाय गुरुशुक्रशनिभ्यस्तराहवे केतुवे नमः। ये ये ग्रह अत्यन्त अनुकूलिताफलसिद्धिरस्तु। ओं सर्वेभ्यो महाजनेभ्यो नमः। हरिः ओं श्री गुरुभ्यो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां श्री भवरोगिणां श्री दक्षिणामूर्तये नमो नमः। ओं ह्रीं क्लीं श्रीमद्विराट्पोतुलब्रह्मेन्द्र स्वामी देवताभ्य नमः। विश्वकर्म भगवान की जय। विश्वकर्म भगवान की पोतुलूरि वीरब्रह्मेन्द्र स्वामी वार की। ओम नमो विश्वकर्मणे नमः। विश्वकर्म जगद्गुरुवे नमः। विश्वकर्मणे नमः। ओम विश्वकर्म जगद्गुरुवे नमः। विश्वब्राह्मणाय नमः। ओम श्रीं ओम ह्रीं क्लीं श्रीमद्विराट्पोतुलब्रह्मेन्द्र स्वामी नमः। ओम ह्रीं क्लीं श्रीमद्विराट्पोतुलब्रह्मेन्द्र स्वामी नमः। ओम ह्रीं क्लीं श्रीमद्विराट्पोतुलब्रह्मेन्द्र स्वामी नमः। जायते आविर्भूतसिद्धं पूजितो यस्मरस्ते सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। कुलभूक्लेशपत्तनभू ओम प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः प्राणायाम विनियोगः। కూర్చోమ్మ నువ్వు కూర్చో పూజ చేసుకో. ఈ మూడేళ్ళు చూడు మూడేళ్ళు పైన అట్లా పట్టుకో మొత్తం. ఓం భుః ఓం భువః ఓం భువః ఓం శుభః ఓం మహః ఓం జనః ఓం తపః ఓం సత్య ఓం సత్యావితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ఆపద్యోతిర్గోమృతం బ్రహ్మ భవద్భవః పెట్టండి. ఓం పాత్రదృక్షద్వారశ్రీ పరమేశ్వర ప్రీత్యర్థం సుభేష్మణ మహోదయం శ్రీ మహావిష్ణురాజ్ఞాయ ప్రవర్తమాన్యస్య ఆద్య బ్రహ్మణ విద్య ప్రవర్త శ్వేతవరః కల్పే వైవంశంతరకలియుగే ప్రథమ పాదే చంపత్రీ విపరతవర్షవరతఖండమేరు దక్షిణ దిగ్భాగే శ్రీశైలం उत्तर ईशान्य प्रदेशे गोदावरस्य कृष्णा गोदावरी मध्य प्रदेश स्वगृहे निवास गृहे समस्त देवता ब्रह्मचार्येण सन्निधौ अस्मिन् वर्तमान व्यावहारिक सम्मान हाय गुड मॉर्निंग व्यावहारिक चान्द्रमाणेन श्री क्रोधी नाम संवत्सरे पुष्यमासे हेमन्त ऋतुः दक्षिण आयने दक्षिण आयने मृगवासे तिथौ एकादशे मुक्कोटि एकादशे नक्षत्रे कृतिका शुभ
శుభయోగే శుభకరణే శుభయోగనయే మంగళం